एकं ब्रह्म द्वितीयं च परिपूर्णं परापरम् इति योगीयते वेदैस्ता वंदे सोमसुंदरम् ज्ञातृज्ञानज्ञेयरूपं विश्वव्याप्यं व्यवस्थितं यं सर्वैरप्यदृश्यो यस्तं वंदे सोमसुंदरम् अश्वमेधादियज्ञैश्च यस्य माराध्यते द्विजै ददाति च फलं तेषां तं वंदे सोमसुंदरम् यं विदित्वा बुधा सर्वे कर्मबन्धविवर्जिता लभन्ते परमा मुक्तिं तं वंदे सोमसुंदरम् देवदेवं यमाराध्य मृकण्डुतनयो मुनि नित्यत्वमगमत्सद्यस्तं तं वंदे सोमसुंदरम् निजनेत्राम्बुजकृतं पूजया परितोप्ययम् श्रीपतिर्लभते चक्रं तं वंदे सोमसुंदरम् येन सर्वं जगत्रुष्टं रक्षितं सहृतं क्रमात् नत्वं विज्ञानमानंदं तं वंदे सोमसुंदरम् यस्मात् परं चापरं च किञ्चिद्वस्तु न विद्यते ईश्वरं सर्वभूतानां तं वंदे सोमसुंदरम् यस्मै वेदाश्च चत्वारो नमस्यन्त वपुर्धरा ईशानां सर्वविद्यानां तं वंदे सोमसुंदरम् यस्य प्रणाममात्रेण सन्ति सर्वा च संपदा सर्वसिद्धिप्रदं शंभुं तं वंदे सोमसुंदरम् यस्य दर्शनमात्रेण ब्रह्महत्यादिपातकं अवश्यं नश्यति क्षिप्रं तं वंदे सोमसुंदरम् उत्तमांग च चरणं ब्रह्मणा विष्णुनापि च न दृश्यते यस्य यत्नस्तं वंदे सोमसुंदरम् वंदे सोमसुंदरम् वंदे सोमसुंदरम् इति श्रीहालस्य महात्मे इन्द्रकृतं श्री सोमसुंदराष्टकं संपूर्णम्। एकं ब्रह्म द्वितीयं च परिपूर्णं परापरम् इति योगीयते वेदैस्ता वंदे सोमसुंदरम् ज्ञातृज्ञानज्ञेयरूपं विश्वव्याप्यं व्यवस्थितं यं सर्वैरप्यदृश्यो यस्तं वंदे सोमसुंदरम् अश्वमेधादियज्ञैश्च यस्य माराध्यते द्विजै ददाति च फलं तेषां तं वंदे सोमसुंदरम् यं विदित्वा बुधा सर्वे कर्मबन्धविवर्जिता
लभन्ते परमा मुक्तिं तं वन्दे सोमसुन्दरम् देवदेवं यमाराध्य मृकण्डुतनयो मुनि नित्यत्वमगमत्सद्यस्तं तं वन्दे सोमसुन्दरम् निजनेत्राम्बुजकृतं पूजया परितोप्ययम् श्रीपतिर्लभते चक्रं तं वन्दे सोमसुन्दरम् येन सर्वं जगत्तुष्टं रक्षितं सहृतं क्रमात् नत्वं विज्ञानमानन्दं तं वन्दे सोमसुन्दरम् यस्मात् परं चापरं च किञ्चिद्वस्तु न विद्यते ईश्वरं सर्वभूतानां तं वन्दे सोमसुन्दरम् यस्मै वेदाश्च चत्वारो नमस्यन्त वपुर्धरा ईशानां सर्वविद्यानां तं वन्दे सोमसुन्दरम् यस्य प्रणाममात्रेण सन्ति सर्वा च सम्पदा सर्वसिद्धिप्रदं शम्भुं तं वन्दे सोमसुन्दरम् यस्य दर्शनमात्रेण ब्रह्महत्यादिपातकम् अवश्यं नश्यति क्षिप्रं तं वन्दे सोमसुन्दरम् उत्तमाङ्ग च चरणं ब्रह्मणा विष्णुनापि च न दृश्यते यस्य यत्नस्थं वन्दे सोमसुन्दरम् वन्दे सोमसुन्दरम् वन्दे सोमसुन्दरम् इति श्रीहालस्य महात्मे इन्द्रकृतं श्री सोमसुन्दराष्टकं सम्पूर्णम्। एकं ब्रह्म द्वितीयं च परिपूर्णं परापरम् इति योगीयते वेदैस्त वन्दे सोमसुन्दरम् ज्ञातृज्ञानज्ञेयरूपं विश्वव्याप्यं व्यवस्थितं यं सर्वैरप्यदृश्यो यस्तं वन्दे सोमसुन्दरम् अश्वमेधादियज्ञैश्च यस्य माराध्यते द्विजै ददाति च फलं तेषां तं वन्दे सोमसुन्दरम् यं विधित्वा बुधा सर्वे कर्मबन्धविवर्जिता लभन्ते परमा मुक्तिं तं वन्दे सोमसुन्दरम् देवदेवं यमाराध्य मृकण्डुतनयो मुनि नित्यत्वमगमत्सद्यस्तं तं वन्दे सोमसुन्दरम् निजनेत्राम्बुजकृतं पूजया परितोप्ययम् श्रीपतिर्लभते चक्रं तं वन्दे सोमसुन्दरम् येन सर्वं जगत्तुष्टं रक्षितं सहृतं क्रमात् नत्वं विज्ञानमानन्दं तं वन्दे सोमसुन्दरम्
यस्मात् परं चापरं च किञ्चिद्वस्तु न विद्यते ईश्वरं सर्वभूतानां तं वन्दे सोमसुन्दरम् यस्मै वेदाश्च चत्वारो नमस्यन्त वपुर्धरा ईशानां सर्वविद्यानां तं वन्दे सोमसुन्दरम् यस्य प्रणाममात्रेण सन्ति सर्वा च सम्पदा सर्वसिद्धिप्रदं शम्भुं तं वन्दे सोमसुन्दरम् यस्य दर्शनमात्रेण ब्रह्महत्यादिपातकम् अवश्यं नश्यति क्षिप्रम् तं वन्दे सोमसुन्दरम् उत्तमाङ्ग च चरणं ब्रह्मणा विष्णुनापि च न दृश्यते यस्य यत्नस्थं वन्दे सोमसुन्दरम् वन्दे सोमसुन्दरम् वन्दे सोमसुन्दरम् इति श्रीहालस्य महात्मे इन्द्रकृतं श्री सोमसुन्दराष्टकं सम्पूर्णम्।